ओम गंगणपतये नमः। आज आप दिव्य उच्छिष्ट गणेश महाकवच श्रवण करने वाले हैं। भगवान गणेश का यह कवच भगवान गणेश की कृपा और सुरक्षा के लिए विशेष माना जाता है। जो व्यक्ति अपने शत्रुओं से परेशान हैं, नकारात्मक ऊर्जा से परेशान हैं, दारिद्रता से परेशान हैं, किसी प्रकार के तंत्र बंधन से परेशान हैं या ग्रह बाधा से परेशान हैं, ऐसे व्यक्तियों को उच्छिष्ट गणेश महाकवच का श्रवण करना चाहिए। इस कवच को नित्य प्रतिदिन पाठ करने का भी प्रयास करना चाहिए। यदि नित्य प्रतिदिन हम नहीं कर सकते तो कम से कम बुधवार के दिन एक पाठ जरूर करें। ऐसा करने से समस्त प्रकार की ग्रह बाधा शांत होती है, शत्रु बाधा से हमें मुक्ति मिलती है और समस्त प्रकार के रोग दोष और दारिद्रता दूर होती है। चलिए श्रवण करते हैं उच्छिष्ट गणेश कवच, जो कि हमने 3 बार मात्र आपको श्रवण कराने के लिए उपलब्ध कराया है। भगवान गणेश का ध्यान करिए और लगातार श्रवण करिए। गणेश भगवान की कृपा प्राप्त करिए। ओम उच्छिष्ट गणेश कवचम देव देव जगन्नाथ सृष्टि स्थिति लयात्मक बिना ध्यानम बिना मंत्रम बिना होमम बिना जपम ये निस्मरण मात्रेण लभ्यते चासु चिंतितम तदेव श्रोतुमिच्छामि कथयस्व जगत् प्रभो। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि गुह्याद् ग्रहतरं महत उच्छिष्ट गणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जने रण्ये गह्वरे चरणाङ्गणे सिन्धुतीरे च गङ्गाया कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यग् जपं चरे स्नान शौचादिकं नास्ति नास्ति निर्बन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय सठाय च वञ्चकाय वरघ्नाय ब्रह्माणि गमनाय च असक्ताय च क्रूराय गुरुदोहरताय च न दातव्यं न दातव्यं न दातव्यं कदाचन गुरुभक्ताय दातव्यं सशिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्राण यान्यथा न च सिद्ध्यति गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्ष सिद्धिदं देहोच्छिष्टैः प्रजप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं पर्याप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं न लभ्यते अथ वक्ष्यामि देवेशि कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलं प्रदम् ओमस्य श्री उच्छिष्ट गणेश कवचस्य गणकऋषिः गायत्री छन्दः उच्छिष्ट गणेश देवता गं बीजं स्वाहा शक्तिं क्लीं कीलकं सर्वाभीष्ट सिद्धये जपे विनियोगः कवचं ऋषिर्मे गणकः पातु शिरसि च निरन्तरं त्राहि मां देवि गायत्री छन्द ऋषिः सदा मुखे हृदये पातु मां नित्यमुच्छिष्ट गणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कां कीलक सर्वाङ्गे विनियोग च सर्वदा पार्श्वद्वयोः सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकं हस्तिवक्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः
पातु करणौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतीश्वरः परः पातु आस्यां जिह्वां स्वयं वपु पदबीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षे तथा त्वग्रे च पृष्ठके सर्वकामाश्च हृत् पातु मां च करद्वये उच्छिष्टाय च हृदये वह्निबीजं तथोदरे मायाबीजं च तथा कट्यां द्वाऊरु सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसा पादपर्यन्तम् उच्छिष्टगणनायकः आपादमस्तकान्तं च उमापुत्रस्य पातु मां दिशोष्टौ च तथा कासे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च संग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद् विनिर्गतं त्रैलोक्ये सततं पातु दुभुजस्य चतुर्भुजः बाह्यामाभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः सर्वसिद्धिप्रदं देवी कवचं सिद्धिदम् एकान्ते प्रजपेन्मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचमुच्छिष्टो गणनायकं सर्वपरमसुदेवेशी इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणां शिवपुत्रः सदा पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु मां कामविह्वलः सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पञ्चमोदकरः पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु मां च धनेश्वरः गदाधरः सदा पातु मां काममोहितः नग्ननारीरतः पातु मां च गणेश्वरः अक्षयम्बरदः पातु शक्तियुक्तः सदावतु भालचन्द्रः सदा पातु नानारत्नविभूषितः उच्छिष्टगणनाथश्च मदाघूर्णितलोचनः नार्योनिरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु मां भगवल्लभः जटाधरः सदा पातु मां च किरीटिकः पद्मासनस्थितः पातु रक्तवर्णश्च पातु मां नग्नसाममदोन्मत्तः पातु मां गणदैवतः वामाङ्गे सुन्दरीयुक्तः पातु मां मनमत्प्रभुः क्षेत्रयः पिसितं पातु मां श्रुतिपाठकः भूषाढ्यस्तु मां पातु नानाभोगशमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथः च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः बालकगणाध्यक्षो गजदन्तो गणेश्वरः हरबीजगणेशश्च भद्राक्षगणनायकः दिव्यौषधिसमुद्भूतो गणेशाश्चिन्तितः प्रदः लवणस्य गणाध्यक्षो मृत्तिकागणनायकः तण्डुलाक्षगणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकागणाध्यक्षो रुद्राक्षगणदैवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चानना
चतुर्वक्त्र षडानन गणेश्वरः मयूरवाहनः पातु पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां रसिपूजितः पातु मां सर्वदा देवो देवदानव पूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुः प्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु भूमिस्थं च सदा पातु पातालस्थं च पातु माम् अन्तरिक्षे सदा पातु आकाशस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु माम् बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनुं राजद्वारस्थितं पातु पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्म विष्णु शिवार्चितः फलश्रुति इदं तु कवचं देवी पठनात् सर्वसिद्धिदं शिष्टगणनाथश्च समन्त्रं कवचं परं स्मरणात् भूभुजत्वं च लभते शाङ्गतां ध्रुवं वाचः सिद्धिकरं शीघ्रं परसैन्यं विदारणं प्रातरमध्याह्नसायान्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजने मानदायकं सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकं सुदार सुप्रजा सौख्यं सर्वसिद्धिकरं नृणां जले थवा नले रण्ये सिन्धुतीरे सरित्तटे शमशाने दूरदेशे च रणे पर्वत गह्वरे राजद्वारे भये घोरे निर्भयो जायते ध्रुवं सागरे च महासीते दुर्भिक्षे दुष्ट संकटे भूत प्रेत पिशाचादि यक्ष राक्षसजे भये राक्षसी यक्षिणी क्रूरा शाकनी डाकनी गणा राज मृत्युहरं देवी कवचं कामधेनुवत् अनंत फलदं सति मोक्षं च पार्वती कवचेन विना मन्त्रं यो जपेत् गणनायकम् इह जन्मनि पापिष्ठो जन्मान्ते मूषको भवेत् इति परम रहस्यं देवदेवार्चनं च कवच परम दिव्यं पार्वती पुत्र रूपं पठति परम सौभाग्यैश्वर्य मोक्षप्रदं च लभति सकल सौख्यं शक्तिपुत्र प्रसादात् रुद्रयामरतन्त्रे उमामहेश्वर संवादे उच्छिष्ट गणेश कवचं सम्पूर्णम् ओम उच्छिष्ट गणेश कवचं देव देव जगन्नाथ सृष्टि स्थिति लयात्मक बिना ध्यानं बिना मंत्रं बिना होमं बिना जपं ये निस्मरण मात्रेण लभ्यते चासु चिन्तितं तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो ईश्वर उवाच शृणु देवि प्रवक्ष्यामि गुह्याद् गह्यतरं महत उच्छिष्ट गणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जने रण्ये गह्वरे चरणाङ्गणे सिन्धुतीरे च गङ्गाया कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यग् जपं चरे स्नान शौचादिकं नास्ति नास्ति निर्बन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय सठाय च वञ्चकाय वराघ्नाय ब्रह्माणि गमनाय च असक्ताय च क्रूराय गुरुदोहराय च न दातव्यं न दातव्यं न दातव्यं कदाचन गुरुभक्ताय दातव्यं शशि
हविष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्राण यान्यथा न च सिद्ध्यति गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदम् देहोच्छिष्टै प्रजप्तव्यम् तथोच्छिष्टैर्महामनुः आकाशे च फलं पर्याप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं न लभ्यते अथ वक्ष्यामि देवेशि कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलं प्रदम् ओमस्य श्री उच्छिष्टगणेश कवचस्य गणकऋषिः गायत्री छन्दः उच्छिष्टगणेश देवता गं बीजं स्वाहा शक्तिं क्लीं कीलकं सर्वाभीष्टसिद्धये जपे विनियोगः कवचं ऋषिर्मे गणकः पातु शिरसि च निरन्तरं त्राहि मां देवि गायत्री छन्द ऋषिः सदा मुखे हृदये पातु मां नित्यमुच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कां कीलक सर्वाङ्गे विनियोग च सर्वदा पार्श्वद्वयोः सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकं हस्तिवक्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु करणौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतीश्वरः परः पातु आस्यां जिह्वां स्वयं वपु तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षे तथा त्वग्रे च पृष्ठके सर्वकामाश्च हृत् पातु मां च करद्वये उच्छिष्टाय च हृदये वह्निबीजं तथोदरे मायाबीजं च तथा कट्यां द्वाऊरु सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसा पादपर्यन्तम् उच्छिष्टगणनायकः आपादमस्तकान्तं च उमापुत्रस्य पातु मां दिशोष्टौ च तथा काशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च संग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद् विनिर्गतं त्रैलोक्ये सततं पातु दुभुजस्य चतुर्भुजः बाह्यामाभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः सर्वसिद्धिप्रदं देवी कवचमृद्धिसिद्धिदम् एकान्ते प्रजपेन्मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचमुच्छिष्टो गणनायकं सर्वपरमसुदेवेशि इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणां शिवपुत्रः सदा पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु मां कामविह्वलः सर्वाभरणभूषाढ्य पातु मां सिन्दूरार्चितः पञ्चमोदकरः पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु मां च धनेश्वरः गदाधरः सदा पातु मां काममोहितः नग्ननारीरतः पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तः सदावतु भालचन्द्रः सदा पातु नानारत्नविभूषितः उच्छिष्टगणनाथश्च मदाघूर्णितलोचनः नार्योनिरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु मां भगवल्लभः जटाधरः सदा
पातु पातु मां च किरीटिकः पद्मासनस्थितः पातु रक्तवर्णश्च पातु मां नग्नसाममदोन्मत्तः पातु मां गणदैवतः वामाङ्गे सुन्दरीयुक्तः पातु मां मनमत्प्रभुः क्षेत्रयः पिसितं पातु पातु मां श्रुतिपाठकः भूषाढ्यस्तु मां पातु नानाभोगशमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरत्नचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथः च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः बालकगणाध्यक्षो गजदन्तो गणेश्वरः हरबीजगणेशश्च भद्राक्षगणनायकः दिव्यौषधिसमुद्भूतो गणेशाश्चिन्तितः प्रदः लवणस्य गणाध्यक्षो मृत्तिकागणनायकः तण्डुलाक्षगणाध्यक्षो होमयश्च गणेश्वरः स्फटिकागणाध्यक्षो रुद्राक्षगणदैवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चाननश्चतुर्वक्त्रषडानन गणेश्वरः मयूरवाहनः पातु पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां रसिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुः प्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु भूमिस्थं च सदा पातु पातालस्थं च पातु माम् अन्तरिक्षे सदा पातु आकाशस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु माम् बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनुं राजद्वारस्थितं पातु पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्म विष्णु शिवार्चितः फलश्रुति इदं तु कवचं देवी पठनात् सर्वसिद्धिदं शिष्टगणनाथश्च समन्त्रं कवचं परं स्मरणात् भूभुजत्वं च लभते सांगतां ध्रुवं वाचः सिद्धिकरं शीघ्रं परसैन्यं विदारणं प्रातरमध्याह्नसायान्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजने मानदायकं सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकं सुदार सुप्रजा सौख्यं सर्वसिद्धिकरं नृणां जले थवा नले रण्ये सिन्धुतीरे सरित्तटे शमशाने दूरदेशे च रणे पर्वत गह्वरे राजद्वारे भये घोरे निर्भयो जायते ध्रुवं सागरे च महासीते दुर्भिक्षे दुष्ट संकटे भूत प्रेत पिशाचादि यक्ष राक्षसजे भये राक्षसी यक्षणी क्रूरा शाकनी डाकनी गणा राज मृत्युहरं देवी कवचं कामधेनुवत् अनंत फलदं सति मोक्षं च पार्वती कवचेन विना मंत्रं यो जपेत् गणनायकम् इह जन्मनि पापिष्ठो जन्मान्ते मूषको भवेत् इति परमा रहस्यं देवदेवार्चनं च कवच परम दिव्यं पार्वती पुत्र रूपं पठति परम सौभाग्यैश्वर्य मोक्षप्रदं च लभति सकल सौख्यं शक्ति पुत्र प्रसादात् रुद्रयामलतन्त्रे उमामहेश्वर संवादे उच्छिष्ट गणेश कवचं सम्पूर्णम् ओम उच्छिष्ट गणेश कवचं देव देव जगन्नाथ सृष्टि स्थिति लयात्मक बिना ध्यानं बिना मंत्रं बिना होम
होमं विना जपं ये निस्मरण मात्रेण लभ्यते चासु चिन्तितं तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि गुह्याद् ग्रहतरं महत उच्छिष्ट गणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जने रण्ये गह्वरे चरणाङ्गणे सिन्धुतीरे च गङ्गाया कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यग् जपं चरे स्नान शौचादिकं नास्ति नास्ति निर्बन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय शठाय च वञ्चकाय वरघ्नाय ब्रह्माणि गमनाय च असक्ताय च क्रूराय गुरुदोहराय च न दातव्यं न दातव्यं न दातव्यं कदाचन गुरुभक्ताय दातव्यं सशिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्राण यान्यथा न च सिद्ध्यति गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्ष सिद्धिदं देहोच्छिष्टैः प्रजप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं पर्याप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं न लभ्यते अथ वक्ष्यामि देवेशि कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलं प्रदम् ओमस्य श्री उच्छिष्टगणेश कवचस्य गणकऋषिः गायत्री छन्दः उच्छिष्टगणेश देवता गं बीजं स्वाहा शक्तिं क्लीं कीलकं सर्वाभीष्टसिद्धये जपे विनियोगः कवचं ऋषिर्मे गणकः पातु शिरसि च निरन्तरं त्राहि मां देवि गायत्री छन्द ऋषिः सदा मुखे हृदये पातु मां नित्यमुच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कां कीलक सर्वाङ्गे विनियोग च सर्वदा पार्श्वद्वयोः सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकं हस्तिवक्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु करणौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतीश्वरः परः पातु आस्यां जिह्वां स्वयं वपु पदबीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षे तथा त्वग्रे च पृष्ठके सर्वकामाश्च हृत् पातु मां च करद्वये उच्छिष्टाय च हृदये वह्निबीजं तथोदरे मायाबीजं च तथा कट्यां द्वाऊरु सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसा पादपर्यन्तम् उच्छिष्टगणनायकः आपादमस्तकान्तं च उमापुत्रस्य पातु मां दिशोष्टौ च तथा काशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः
जले नले च संग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद् विनिर्गतं त्रैलोक्ये सततं पातु दुभुजस्य चतुर्भुजः बाह्यामाभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः सर्वसिद्धिप्रदं देवी कवचं सिद्धिदम् एकान्ते प्रजपेन्मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचमुच्छिष्टो गणनायकं सर्वपरमसुदेवेसि इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणां शिवपुत्रः सदा पातु पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु पातु मां कामविह्वलः सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पञ्चमोदकरः पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु मां च धनेश्वरः गदाधरः सदा पातु मां काममोहितः नग्ननारीरतः पातु मां च गणेश्वरः अक्षयम्बरदः पातु शक्तियुक्तः सदावतु भालचन्द्रः सदा पातु नानारत्नविभूषितः उच्छिष्टगणनाथश्च मदाघूर्णितलोचनः नार्योनिरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु मां भगवल्लभः जटाधरः सदा पातु मां च किरीटिकः पद्मासनस्थितः पातु रक्तवर्णश्च पातु मां नग्नसाममदोन्मत्तः पातु मां गणदैवतः वामाङ्गे सुन्दरीयुक्तः पातु मां मनमत्प्रभुः क्षेत्रयः पिसितं पातु मां श्रुतिपाठकः भूषाढ्यस्तु मां पातु नानाभोगसमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरत्नचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथः च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः बालकगणाध्यक्षो गजदन्तो गणेश्वरः हरबीजगणेशश्च भद्राक्षगणनायकः दिव्यौषधिसमुद्भूतो गणेशाश्चिन्तितः प्रदः लवणस्य गणाध्यक्षो मृत्तिकागणनायकः तण्डुलाक्षगणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकागणाध्यक्षो रुद्राक्षगणदैवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चाननश्चतुर्वक्त्रषडानन गणेश्वरः मयूरवाहनः पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां रसिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुः प्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु भूमिस्थं च सदा पातु पातालस्थं च पातु माम् अन्तरिक्षे सदा पातु आकाशस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु माम् बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनुं राजद्वारस्थितं पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्म विष्णु शिवार्चितः फलश्रुति इदं तु कवचं देवी पठनात् सर्वसिद्धिदं शिष्टगणनाथश्च समन्त्रं कवचं परं स्मरणात् भूभुजत्वं च लभते सांगतां ध्रुवं वाचः सिद्धिकरं शीघ्रं परसैन्यं विदारणं प्रातरमध्याह्नसायान्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ
पूजने मानदायकं सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकं सुदार सुप्रजा सौख्यं सर्वसिद्धिकरं नृणां जलेऽथवा नलेरण्ये सिन्धुतीरे सरित्तटे शमशाने दूरदेशे च रणे पर्वत गह्वरे राजद्वारे भये घोरे निर्भयो जायते ध्रुवं सागरे च महासीते दुर्भिक्षे दुष्ट संकटे भूत प्रेत पिशाचादि यक्ष राक्षसजे भये राक्षसी यक्षिणी क्रूरा शाकनी डाकनी गणा राज मृत्युहरं देवी कवचं कामधेनुवत् अनंत फलदं सति मोक्षं च पार्वती कवचेन विना मन्त्रं यो जपेत् गणनायकम् इह जन्मनि पापिष्ठो जन्मान्ते मूषको भवेत् इति परमा रहस्यं देवदेवार्चनं च कवच परम दिव्यं पार्वती पुत्र रूपं पठति परम सौभाग्यैश्वर्य मोक्षप्रदं च लभति सकल सौख्यं शक्ति पुत्र प्रसादात् रुद्रयामरतन्त्रे उमामहेश्वर संवादे उच्छिष्ट गणेश कवचं सम्पूर्णम्।